श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीकामासिकाष्टकं श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा ह्यदि। श्रुतीनामुत्तरं भागं वेगवन्त्याञ्च दक्षिणं कामाददिवसत् जीयात् कच्चिदद्भुतकेसरी तपनेन्द्रगिरिनयनः तापानपचिनोतुः नः तापनीयरहस्यानां सारः कामासिका हरिः आकण्ठमादिपुरुषं कण्ठरीवमपरि कुण्ठितारातितं वेगोपकण्ठसङ्घात् विमुक्तवैकुण्ठबहुमतिमुपासे बन्धुमखिलस्य जन्तोः बन्धुरपर्यकबन्धरमणीयं विषमविलोचनमीडे वेगवती पुष्णकेलिनरसिंहं स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीनसर्वेन्द्रियः पर्यङ्कस्तरधारणा प्रकटितप्रत्यङ्मुखावस्थितिः प्रायेण प्रणिपेदुषां प्रभुरसौ योगं निजं शिक्षयन् कामानाथानुता देशजगतां कामासिकाकेसरी विकस्वरणकस्वरुक्षतहिरण्यवक्षस्थली विनिर्घनविनिर्गलद्रुधिरसिन्धुसन्ध्यायिताः अवन्तु मदनासि कामानुज पञ्चवक्त्रस्य माम् अहं प्रथमकामितः प्रकटिताः वा बाहवः सटापटलभीषणे सरबसाट्टहासोद्भटे स्फुरत्कृदि परिस्फुटद् भ्रुकुटिकेऽपि वक्त्रे कृते कृपाकपटकेसरिन् धनुजण्डिबदत्तस्तना सरोजसदृशा दृशा गतिभिषज्य ते व्यजज्यते त्वयि रक्षति रक्षकैः किमन्यैः त्वयि चारक्षति रक्षकैः किमन्यैः इति निश्चितधीः श्रयामि नित्यं नृहरे वेगवती तटाश्रयं त्वाम् इत्थं स्तुतः सकृदिहाष्टभिरेशपद्यैः श्रीवेङ्कटेशरचितैर्श्रितदशेन्द्रिवत्यः दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिकानरहरि वितनोतु कामान् इति श्रीकामासि अष्टकं समाप्तं। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।